अनुवादः कृतः इत्यर्थः। एवं कैश्चित् भक्तिः 9 विधा मन्यते, कैश्चित् 8 विधा मन्यते, कैश्चित् 10 विधा मन्यते। एतादृश भक्तिपदार्थः प्रियः यस्याः सा भक्तिप्रिया इत्युच्यते। भक्तिगम्या, भक्तिः गम्या भक्त्या सम्राधनेन गम्या प्रत्यक्षा वा भक्तिगम्या इत्युच्यते। तथा च ब्रह्मसूत्रम् अपि सम्राधने प्रत्यक्षानुमानाभ्याम् इति। सम्राधनं च प्रत्यक्षेनापि कर्तुं शक्यते, अनुमानेनापि कर्तुं शक्यते। तर्हि किं नाम सम्राधनम् इति चेत् भगवत्पादैः शङ्कराचार्यैः उक्तं सम्राधनं च भक्तिज्ञानप्रणिधानाद्यनुष्ठानम् इति। भक्तिः नाम ध्यानं, भक्तिः नाम अनुष्ठानं, भक्तिः नाम प्रणिधानम्। एवं प्रत्यक्षादि विषयैः गम्या भक्तिगम्या इत्युच्यते। तथा च श्रुतिः पराञ्चिखानि व्यतृणत् स्वयंभूस्तस्मात् परां पश्यति नान्तरात्मन् कश्चिद्धीरः प्रत्यगात्मानमैक्षदावृत्तचक्षुस्सन् अमृतत्वमिच्छन् इति कठोपनिषदः वाच्यम्। पराञ्चिखानि व्यतृणत् स्वयंभूस्तस्मात् परां पश्यति नान्तरात्मन् इति। परमेश्वरः इन्द्रियाणि पराङ्मुखान्येव सृष्टवान् अस्ति। तस्माद्धेतोः सर्वपुरुषः परागेव पश्यति न तु अन्तरात्मन्। आत्मान इन्द्रियग्राह्यः सूक्ष्मत्वात्। इमानि इन्द्रियाणि नेत्र श्रोत्र जिह्व घ्राण चर्माख्यानि पञ्च इन्द्रियाणि स्थूलपदार्थानेव गृह्णन्ति। तर्हि स्थूलपदार्थग्राहकैः एतैः इन्द्रियैः सूक्ष्मरूपा आत्मानं विज्ञातुं न शक्यते। तर्हि कथं वा आत्मनः विज्ञानम् इति चेदुच्यते कश्चिद्धीरः प्रत्यगात्मानमैक्षत् आवृत्तचक्षुस्सन् अमृतत्वमिच्छन् इति। आवृत्तचक्षुस्सन् धीरः मुमुक्षुः आत्मानं पश्यति इति उच्यते। अंतःकरणमेव प्रणिधा साधकानां गतिः इत्युच्यते। अंतःकरणं शुद्धं भवेत्, बाह्यविषयेभ्यः विमुखीभूय एकाग्रतया शास्त्राचार्याणाम् उपदेशः शृणुयात्। विमुक्तभावाः सन् बाह्यविषयेभ्यः विमुक्तः सन् एकाग्रचित्ततया गुरूणाम् उपदेशः शृणुयात्। श्रुत्वा च श्रवणमनननिधिध्यासनं कुर्यात्। तदा च आत्मानं द्रष्टुं शक्यते। इत्येवं प्रत्यगात्मा अपि भक्त्या एव लभ्यते इति इह प्रतिपादितं। तथा च स्मृतिः योगिनस्तं प्रपश्यन्ति भगवन्तं सनातनम् इति। योगिनः अपि भक्त्या एव तं सनातनं भगवन्तं प्रपश्यन्ति इति तदर्थः। अत्र च योगसूत्रे अपि उक्तम् ईश्वरप्रणिधानात् इति। प्रकृष्टेन निधानं प्रणिधानम् इत्युच्यते। अर्थात् या पञ्चरूप चित्तवृत्तिः उक्ता तत्र या एकाग्ररूपा चित्तवृत्तिः तस्याः चित्तवृत्तेः प्रणिधानं यदि ईश्वरविषयकं भवति तदा समाधिः लभ्यते इत्युक्तम्। अर्थात् आदौ यम नियम आसन प्राणायाम प्रत्याहार धारण ध्यान समाधि इत्येवं एकः समुच्चयः समाधिप्राप्तये उक्तः। तदनन्तरम् ईश्वरप्रणिधानात् वा इत्युक्तम्। अर्थात् ईश्वरविषयिणी या अत्यन्ता प्रीतिः मुख्या भक्तिः इति उच्यते तया भक्त्या अपि समाधिः प्राप्यते। राजमार्तण्डे प्रणिधानपदस्य भक्तिपरतया व्याख्यानात्। तथा च उक्तम् अव्यक्तमपि ब्रह्म भक्त्या प्रत्यक्षं भवति इति श्रुतिस्मृतिभ्याम् अवगमात् इति। अर्थात् ब्रह्म द्विविधं भवति, व्यक्तं ब्रह्म अव्यक्तं ब्रह्म चेति। व्यक्तं ब्रह्म नाम किञ्चित् मूर्तिविशेषं परिकल्प्य तमेव लक्ष्यीकृत्य तद्ध्यानपरः भवति चेत् व्यक्तं ब्रह्म इत्युच्यते। अव्यक्तं ब्रह्म नाम निर्गुणाकारं निराकारं ब्रह्म अव्यक्तं ब्रह्म इत्युच्यते। तादृश अव्यक्तमपि ब्रह्म भक्त्या एव प्रत्यक्षं भवति इति उच्यते। तथा च भगवतः वचनमपि उच्यते भक्त्या त्वनन्यया शक्यो अहमेवं विधोऽर्जुन इति। अहं च भक्त्या एव प्राप्तुं शक्नोमि इति तदर्थः। तथा च ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप इति। किं ज्ञातुं किं द्रष्टुं किं च प्रवेष्टुम् इति चेत् आह ब्रह्मभावाख्यो मोक्षः इति। सोऽपि मोक्षः भक्त्या एव लभ्यते। तेन गम्यपदस्य प्राप्यपरत्वेनापि व्याख्या कर्तव्या इत्युच्यते। ब्रह्मसंस्थो अमृतत्वमेति इति श्रुतौ निष्ठापर्याय भक्तिवाचिना संस्थापदेन तथा प्रतिपादनात्।
यः ब्रह्मसंस्थः भवति सः अमृतत्वमेति इति। अर्थात् यः ब्रह्मध्यानपरः भवति, तल्लीनः भवति, तत्परः भवति, सः अवश्यम् अमृतत्वमेति इति तदर्थः। अत्र गम्यपदस्य निष्ठापर्यायतः अपि प्रयोगः कृतः। अत एव भक्तिमीमांसायाम् उक्तं तत्संस्थस्य मोक्षोपदेशात् इति। तथा च ब्रह्ममीमांसायाम् उक्तं तन्निष्ठस्य मोक्षोपदेशम् इति सूत्रं च। अतः भक्त्या गम्या भक्तिगम्या इति उच्यते। तथा च नित्यातन्त्रे अपि अखिल भक्तिपदार्थ भक्तिवचनकथन नित्या षोडशिकारूपमिति ग्रन्थः, तस्मिन् भक्तिलक्षणकथनपूर्वकं तस्याः अखिलपुरुषार्थप्रदत्वम् उक्तम्। उक्तञ्च उक्तलक्षणसम्पन्ने गुरौ तत्प्रोक्तयोस्तथा विद्यानुष्ठानयोस्थैर्यधियः संशयनाशिनी तारकत्वा प्रमतत्वे भक्तिरुक्ता अखिलार्थदा यया विहीननियतमिहामुत्र च दुःखिता। ईदृश भक्त्या यः विहीनः भवति सः अवश्यम् अमुष्मिन् लोके तथा च परलोके दुःखितः भवति इति तदर्थः। एतावता भक्तिपदार्थः भगवति प्रीतिपरः, भजनपरः, सेवापरः प्रतिपादितः। अधुना भक्तिः नाम लक्षणा इत्युच्यते। भक्तिशब्दस्य लक्षणाप्रत्यय कुतः आश्रयणम् इति चेदुच्यते विशिष्टशक्तिकानां सत्यज्ञानादिपदानां निर्धर्मकवाचक अयोग्यत्वात् इति। उपासनं द्विविधं विशिष्टशक्तिकानां सत्यज्ञानादिपदानां निर्धर्मकब्रह्मवाचकत्वायोगात्। किं विशिष्टवाचकत्वं? विशिष्टशक्तिकानामिति कथं किं विशिष्टशक्तिकानि इमानि वदामि? सत्यज्ञानमनन्तमिति वदामि। विशिष्टशक्तिकानि इति खलु उक्तं। किं विशिष्टे शक्तिः एतेषाम्? वेदान्तिनः सत्यं ज्ञानम् अनन्तमिति इमानि पदानि विशिष्टशक्तिकानि इति उक्तं। किं विशिष्टे शक्तिः? लक्ष्यार्थे तु लक्षणीयं खलु। शक्तिः कुत्र इति परब्रह्मणि लक्षणा इति उक्तं। विशिष्टे शक्तिः किं विशिष्टे? सत्यत्वाद् विशिष्टे शक्तिः। उपासनं च द्विविधं भवति, सगुणोपासनं निर्गुणोपासनं चेति। सत्यज्ञानम् अनन्तं ब्रह्म इति लक्षणम् उक्तं। लक्षणं च द्विविधं भवति, स्वरूपलक्षणं न तत्र लक्षणं स्वीक्रियते इति उक्तं खलु। कथं तत्र सम्बन्धः? अन्वयः कथम् इति लक्षणागम्य किमस्ति? भक्तिगम्य इति। भक्तिगम्य इत्यस्य लक्षणागम्य इत्यर्थः। भक्तिः लक्षणा तया बोध्या। कथं बोध्यते इति? लक्षणा नाम का लक्षणा? गङ्गायां घोष इत्यत्र तथैव खलु। इदानीं कस्य पदस्य कुत्र लक्षणं? भक्तिपदस्य गम्यपदस्य। तैः उक्तं खलु सत्यं ज्ञानमनन्तं ब्रह्म इति। विशिष्टवाचकानां सत्यं ज्ञानम् इति इमानि पदानि ब्रह्मपराणि सन्ति। अधुना अम्बा ललिताम्बा इत्युक्ते साकाररूपं परित्यज्य निर्गुणं निराकारं परं ब्रह्म उच्यते। लक्षणया सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यस्ति खलु श्रुतिवाक्यं। तत्र विद्यमानपदैः लक्षणावृत्त्या बोध्यते इयमेव देवी इति। तामेव देवीं वेदान्तिनः कथयन्ति परब्रह्म। लक्ष्यार्थः देवी।
देवी परन्तु देवी पदं न वक्तव्यं परब्रह्म इति पदं वक्तव्यम् भक्तिशब्दस्य लक्षणायां प्रयोगः कुत्र दृश्यते इति चेदुच्यते सर्वेषां वैकमन्त्रमैतिशायिनस्य भक्तिपरत्वात् सवमानाधिकारो हि इति जैमिनीसूत्रे भक्तिशब्दस्य लक्षणायां प्रयोगः कृतः अस्ति। तथा च अस्माकीने जैमिनीः सन्ति कुत्र सन्ति आगतं वा जैमिनीः कथयन्तु न दृष्टं द्रष्टव्यं ललितासहस्रनामभाष्ये वेदान्तविचारः अस्ति मीमांसाविचारः अस्ति तान्त्रिकविचारः अस्ति आलङ्कारिकाणां लक्षणविचारः अस्ति सर्वशास्त्रप्रवीणः महान् योगी अपि वर्तते भास्कररायः तेन प्रणीतं ललितासहस्रनामस्तोत्रस्य भाष्यम् अवश्यं शास्त्राध्येतृभिः पठनीयम् सर्वेषां शास्त्राणां समन्वयः अत्र रमणीयतया प्रदर्शितः अस्ति। वेदान्तः इति उच्चस्तरः मीमांसा इति कर्मकाण्डपरः इति पृथक् पृथक् भवन्ति खलु सर्वेषामपि शास्त्राणां सर्वेषां मार्गाणां समन्वयः वर्तते सः समन्वयः अत्र दर्शितः वेदान्तिनां ज्ञानमार्गः उपासकानाम् उपासनामार्गः मीमांसकानां कर्ममार्गः सर्वेषामपि समन्वयः अत्र दर्शितः योगिनां योगमार्गः तान्त्रिकाणां सोऽपि अत्र अस्ति आस्माकीने शिवस्तवे अपि आस्माकीने इत्युक्ते भवति एव आस्माकीने इति ग्रन्थकारः दत्तवान् शिवस्तवे अपि भक्तिपदस्य लक्षणानि किमीये आस्माकीने इति कथयति चेत् त्वया प्रणीतमिति अर्थः त्वया प्रणीतो वा ग्रन्थः केन तत् तदेव न मे भक्तिश्रीमन्महिम परमाणोरपि नुतौ तथापि त्वद्भक्तिं व्यतनवमवष्टभ्य किमपि न मञ्चाक्रोशन्ति प्रवचनमथापि प्रववृते यथा भक्ते लोक्या परशिवनशक्त्या स्वगतया इत्यत्रापि यः भक्तिशब्दः प्रयुक्तः स च भक्तिशब्दः तद्वाक्यं भक्तिशब्दः कुत्र आगतः यया भक्त्या लोके परशिवनशक्त्या स्वगतया इत्यत्र यः भक्तिशब्दः प्रयुक्तः पुनः तद्वाक्यं तत्र स्पष्टम् यया भक्त्या लोके परशिवनशक्त्या स्वगतया न शक्त्या शक्त्या न अपि तु लक्षणं भक्त्या शक्त्या न अपि तु भक्त्या इत्युक्ते लक्षणया अग्रे अत्र यः भक्तिशब्दः प्रयुक्तः सोऽपि लक्षणपरतया एव प्रयुक्तः लक्षणापरतया प्रयुक्तः अतः भक्त्या गम्या बोध्या भक्त्या लक्षणया गम्या बोध्या भक्तिगम्या इत्युच्यते ईदृशभक्तेः उक्तलक्षणायाः वश्या भक्तिवश्या इति उच्यते स्वतन्त्रापि भक्तिः पारतन्त्र्यमश्नुष इति वचनात् भयापः भयानि जलस्थलादिप्रभृतीनि अपहन्ति विनश्यन्ति इति भयापः आनन्दं ब्रह्मणो विद्वान् भयानि जलस्थलादिप्रभृतीनि सर्वाणि जलस्थलादि प्रयुक्तानि इत्युक्ते भयस्थानानि भवति किञ्चित् प्रवाहादिकं भवति चेत् अस्माभ्यं भीतिः जायते तादृश अवसरे अस्माभिः देवी स्मर्तव्या आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्चन इति श्रुते
जलस्थलादिप्रयुक्तानि भयानि स्थलानि अपहन्ति अपहन्ति इत्यस्य कः अर्थः उक्तः विनश्यन्ति इति वा अपहन्ति भयानि विनाशयति अपहन्ति इत्युक्तौ विनाशयति विनाशयति इति भयावहः तदुक्तं वायुपुराणे अरण्ये प्रान्तरे वापि जले वापि स्थलेऽपि वा व्याघ्रकुम्भीरचोरेभ्यो भयस्थाने विशेषतः आधिष्वपि च सर्वेषु देवीनामानि कीर्तयेत् इति एवम् एतादृश अवस्थासु देव्याः नामानि अनुष्ठेयानि इति उच्यते नामानि संकीर्तनीयानि इति शाम्भवी शम्भोः इयं स्त्री शाम्भवी इत्युच्यते अथवा शाम्भवानाम् इयं माता शाम्भवी इत्युच्यते तथा शाम्भवानां शम्भुः पुत्र शम्भुः पुत्र इत्युक्ते तेषां माता शाम्भवी इति न वक्तुं शक्यते तथा च योगशास्त्रे मुद्राविशेषस्यापि इदं नाम अस्ति तत्र लक्षणमुक्तं मुद्राविशेषस्य अन्तर्लक्ष्यं बहिर्दृष्टिर्निमेषोन्मेषवर्जिता एषा सा शाम्भवी मुद्रा सर्वतन्त्रेषु गोपिता इति मुद्राविशेषस्य नामापि शाम्भवी इत्यनेन गीयते तथा च कल्पसूत्रे दीक्षाः तिस्रः उक्ताः शाम्भवी मान्त्री शाक्ती चेति तत्र तल्लक्षणं विभज्य देवी भागवते उक्तम् अष्टवर्षा च शाम्भवी इति तद्रूपा वा शाम्भवी इति उच्यते शाम्भवी शारदाराध्या शारदैः तद्रूपा नाम अष्टवर्षा च इति कन्याविशेषस्य नाम उक्तं कन्यारूपा अपि शाम्भवी इति कन्याविशेषस्य नाम अष्टवर्षा च शाम्भवी इति तद्रूपा अपि शाम्भवी भवति कन्यका पूजा क्रियते खलु सुवासिनी पूजा कन्यका पूजा क्रियते तदानीं एषा कन्यका अस्ति इति भावना न भवेत् एषा साक्षात् शाम्भवी ललितादेवी अस्ति इति भावना भवेत् तदानीं तेन रूपेण अनुगृह्णाति शारदाराध्या शारदया सरस्वत्या वाग्देवताभिष्टा आराध्या शारदाराध्या अथवा शारदे शरदृतौ वर्षादौ वा आराध्या शाराध्या अथ शरत्समाः संवत्सरः इत्यमरात् शारदैः विशारदैः पण्डितैः वा आराध्या शारदाराध्या शालीनाख्य आश्रमविशेषशीलैः वा आराध्या शारदाराध्या शालीनाख्य आश्रमविशेषः आश्रमेषु अपि अवान्तरभेदाः भवन्ति प्राजापत्यम् एवं शालीनाख्य आश्रमविशेषः आश्रमेषु इत्युक्ते केषु आश्रमेषु ब्रह्मचर्याश्रमेषु वा के आश्रमः चत्वारः आश्रमाः ब्रह्मचर्यादयः खलु तेषाम् अवान्तरभेदः अस्ति वा कुत्र अस्ति अवान्तरभेदः कुत्र उक्तः मीमांसकैः श्रुतो वा न श्रुतः चिन्तनीयम् अस्य कः अर्थः अन्ये आश्रमाः अवान्तराश्रमाः सन्ति तत्र शालीना किम् उक्तं शालीनाख्य आश्रमः तस्य आश्रमस्य कः अर्थः तदाश्रमवासिनः ये भवन्ति ते सत्त्वगुणाः युक्ताः भवन्ति नाम एकस्य आश्रमस्य प्राजापत्यमित्यस्य आश्रमस्य दण्डपाणिस्सन् अटेत् इत्येवं सर्वस्यापि आश्रमस्य एकैकः
गुणः उक्तः तद्वत् शालीनाख्य आश्रमवासिनामपि गुणः उक्तः ते सत्त्वगुणयुक्ताः भवन्ति इति शारदाः भवन्ति विशारदाः भवन्ति तैः आराध्या शारदाराध्या सन्यासीषु अस्ति तथैव अत्र क्वचित् कुटीचकगुरुदक इति भूमिः तादृशभेदः अत्र शारदा पीतमुक्ते स्यात् शालीने प्रतिभाविनी इति मेदिनीकोशः अकारो वासुदेव स्यादाकारस्तु पितामहः इत्यनेकार्थध्वनिमञ्जर्याम् अभिधानात् ताभ्याम् अस्च आश्च औ आभ्याम् आराध्या इत्यक्षरद्वयश्लेषेण अर्थे सिद्धे शारदा च असौ आराध्या इति कर्मधारयो वा तदुक्तम् अस्च आश्च औ आभ्याम् आराध्या इति शारदाराध्या अकारः आकारः कुत्र शा इत्यत्र खलु कुत्र तेन स्वीकृतः अतः शारदा इत्यत्र तथापि औकारः शारदा इति पदे नास्ति एव न औकारः नापेक्षते न अश्च आश्च अस्च आश्च औ वाक्यं दर्शितवती आभ्याम् आराध्य तर्हि तत्र शारदाशब्देन किं स्वीकृतं पुनः वदतु ततः पूर्वं शारदाशब्देन किमुक्तम् इदानीम् अकारः पितामहो वा अकारः वासुदेवः आकारः पितामहः पितामहः इदानीम् अपेक्षितः कः महेश्वरः सः शारदाशब्दात् लभ्यते वा एवं चेत् त्रिभिः आराध्यः पूर्वस्मिन् वाक्ये किम् उक्तवती अकारो वासुदेवस्य आकारस्तु पितामहः इत्यनेकार्थध्वनिमञ्जर्याम् अभिधानात् ताभ्याम् अनेकार्थश्लेषेण अर्थे सिद्धे शारदा च असौ आराध्या इति कर्मधारः शारदा च असौ आराध्या किं सिद्धमेन ततः पूर्वं किञ्चित् वक्तव्यम् अकारः अकारेण कः बोध्यते आकारेण कः बोध्यते अकारः वासुदेवः ततः पूर्वं किञ्चित् उक्तं स्यात् मेदिनीकोशम् अथवा आराध्य इत्यत्र स्वीकृतं स्यात् अश्च आश्च इति आस्ते इति औ इति जातम् आभ्याम् आराध्य आराध्य आभ्याम् आराध्य आराध्य शारदा च आराध्या च शारदा आभ्याम् आराध्य इत्युक्ते इदानीं किं लभ्यते पितामहेन ब्रह्मणा वासुदेवेन च आराध्य आराध्य आकारोपि तत्रैव गतः तथा च शारदांशनिरुक्तिः कालीपुराणे शरत्काले पुरा यस्मान् नवम्यां बोधिता सुरैः सा शारदा सा समाख्याता लोके नामे च पीठतः इति ततः शर्वाणि लोके पीठे च
शारदा सा समाख्याता लोके पीठे च नामतः। शर्वाणि शर्वस्य क्षितिमूर्तेः परमशिवस्य शर्व इति संज्ञा। तस्याः स्त्री इत्यस्मिन् अर्थे पुंयोगलक्षणे इन्द्रवरुणभव शर्वरुद्रमृड हिमारण्य यवयवनमातुलाचार्याणाम् आनक इत्यनेन नीष् आनुगागमे च शर्वाणि इति रूपम्। तथा च मङ्गलस्य माता सुकेशी नाम्नी इत्यर्थः। तदुक्तं लैङ्गे पुरा चराचराणां भूतानां धाता विश्वम्भरात्मकः शर्व इत्युच्यते देवः सर्वशास्त्रार्थपारगैः। विश्वम्भरान्मनस्तस्य शर्वस्य परमेष्ठिनः सुकेशी कथ्यते देवी तनुजोऽङ्गारकस्मृतः इति। तथा च वायवीयपुराणे शर्वस्य या तृतीया तु नाम भूमितनस्मृता पत्नी तस्य सुकेशीति पुत्रश्चाङ्गारको मतः इति। ततः शर्मदायिनी शर्मा सुखं स्यादानन्दथुरानन्दश्चर्मशातसुखानि च इत्यमरः। सुखं दातुं शीलमस्याः अस्ति इति शर्मदायिनी। शर्मसात सुनिचा इति अग्निपुराणीयकोशश्च। सुखं भक्तेभ्यः ददाति तेन एषा शर्मदायिनी इति देवी भागवचनात् च शर्मदायिनी इत्युच्यते। इत्येतावत् अस्य श्लोकस्य व्याख्या।